अस्माकं चर्चाविषयः दिनचर्या स्वस्थवृत्तं सदवृत्तम्। आम्, आयुर्वेदे एते सर्वे आरोग्यरक्षणस्य मूलाधाराः। दिनचर्यायाः आरम्भे एव उक्तं ब्रह्मे मुहूर्ते उत्तिष्ठेत स्वास्थ्ययोः रक्षार्थम् आयुषम्। प्राकजागरणेन मनः शुद्धिः प्रसन्न भवति। उत्तिष्ठं किम् अनन्तरं करणीयम्? प्रथमं शौचविधिः। शौचनित्यं सम्यक् कर्तव्यं। ततः दन्तकाष्ठभक्षणं वा दन्तपवनभक्षणं दन्तशुद्धिः। दन्ताः दृढाः, मुखशुद्धिः न भवति, अग्निदीप्तः भवति। ततो नेत्रशुद्ध्यर्थम् अञ्जनविधिः। अञ्जनं नेत्रयोः तेजोवृद्धिं क्लेशविनाशं दृष्टिबलं च करोति। दिने नस्य सेवनम् अपि निर्दिष्टं। नस्यं शिरोरोगप्रतिबन्धकं, स्मरणशक्तिवर्धकं, नासिकां प्रशोधनं च अस्ति। अनन्तरम् अभ्यङ्गः तैलमर्दनम्, अभ्यङ्गं कण्ठेयं बलं वातनिग्रहः निद्रासुखं च लभ्यते। अभ्यङ्गानन्तरं व्यायामात् लभ्यते स्वास्थ्य इत्युक्तं। शरीरबलं, स्थैर्यं, क्षुधा, स्फूर्तिः सर्वं व्यायामेन वर्धते। स्नानं दिनचर्यायाम् अत्यावश्यकम् अस्ति। स्नानं मनः प्रसन्नः भवति, उत्साहः वर्धते, शरीरम् आकर्षकं भवति। एते सर्वे स्वस्थवृत्तस्य भागाः। नियतकालभोजनं, यथामात्रा आहारः, योग्यनिद्रा, संयमः, अनुशासनम् एतेषां पालनं स्वास्थ्यरक्षणस्य अत्यावश्यकम्। सर्वेभ्यः श्रेष्ठः सदवृत्तं, हितभाषणम्, अहिंसा, सत्य, गुरुसेवा, मातृपितृसेवा, मित्रसम्बन्धेषु सौहार्दम् एतत् मनसः शुद्धिं करोति। सदवृत्तेन समाजस्वास्थ्यम् अपि समृद्धं भवति।